दैवचमत्कृतिः। वर्गेषु अक्षराणां परिचयाय छात्राणाम् एव नामानि मया प्रयुक्तानि भवन्ति। तदनु परिवारजनानां नामानि 46 अक्षराणि खलु। काचित् पद्मावती नाम छात्रा। अक्षराणाम् अध्ययने शकारपर्यन्तं वयं प्राप्तवन्तः। पदं वदतु इति मया पृष्टे सा तमिळ्भाषाप्रभावेण शेषः इति अवदत्। सकारः प्राप्तः, शकारः प्राप्तः इति पाठे ध्यानं करणीयम् आसीत्। परन्तु अहं तत् कर्तुं न शक्तवती। स ईशः शेषः वा, विष्णुतल्पः शेषः वा, शेषाद्रिः शेषः वा इति अहं ज्ञातुम् इष्टवती। शेषः एव इति उक्त्वा पितुः शैशवे प्रवृत्तां घटनां सा श्रावितवती। तत् श्रुत्वा विस्मिता अहम् एवं चिन्तयामि, दैवं कथम् अस्माकं जीवने प्रकटितं भवति, तादृशं प्रकटनं वयं सर्वथा अभिज्ञातुं शक्नुमः वा? दैनन्दिनजीवनव्यापृत्या कियन्ति वा दैवकार्याणि अस्माभिः अलक्षितानि तिष्ठन्ति? पद्मावत्याः कथायाः अनुवर्तनं करवाम। यदा पद्मावत्याः पिता तत् सहोदरः च यमलौ नवजातशिशू आस्तां तदा प्रवृत्ता एषा घटना। कस्मिंश्चित् दिने तौ खट्वायां शायितौ आस्ताम्। तदा कथमपि कश्चन नागः खट्वायाः समीपम् आगतः। सर्वे नागाः आदिशेषसन्ततिः इति मन्यमाना माता तिरुवेङ्कटमम्बा नाम्नी तं दृष्ट्वा झटिति सप्रतिज्ञं तं प्रार्थितवती, मम शिशू त्यज इति। तुभ्यं क्षीरं ददामि, द्वयोः अन्यतरस्य शिशोः नाम तव एव भवतु इति। शिश्वोः रक्षणं प्रतिज्ञापालने एव अस्ति इति विश्वसती अम्बा शिशू खट्वास्थौ एव त्यक्त्वा पाकशालां गत्वा क्षीरं कंसे पूरयित्वा आनीतवती। नागस्य पुरतः स्थापयित्वा नमस्कृतवती च। नागस्य अपसरणं प्रतीक्षमाणा पार्श्वे अचला स्थितवती। क्षीरम् आपीय नागः ततः अपासर्पत्। प्रतिज्ञां पालयन्ती माता यमलयोः अन्यतरं शिशुं शेषनाम्ना भूषितवती, इतरं कृष्णनाम्ना च। पद्मावत्याः उच्चारणेन उत्पन्नां शङ्कां सा एतया कथया निःशेषीकृतवती। एतदनन्तरम् आवां श, ष, स, ह काराणां परिशीलनम् अनुवर्तितवत्यौ।